योगप्रदगणेशस्तोत्रम् कपिल उवाच नमस्ते विघ्नराजाय भक्तानां विघ्नहारिणे अभक्तानां विशेषेण विघ्नकर्त्रेण आकाशाय च भूतानां मनसे चामरेषु ते बुद्ध्यैरिन्द्रियवर्गेषु त्रिविधाय नमो नमः देहानां बिन्दुरूपाय मोहरूपाय देहिनां तयोरभेदभावेषु बोधाय तेन मो नमः साङ्ख्याय वै विदेहानां संयोगानां निजात्मने चतुर्णान् पञ्चमायैव सर्वत्र तेन मो नमः नामरूपात्मकानां वै शक्तिरूपाय ते नमः आत्मनां रवयेतुभ्यम् हे रम्बाय नमो नमः आनन्दानां महाविष्णुरूपाय नेतिधारिणीं शङ्कराय च संयोगे गणपायते कर्मणां कर्मयोगाय ज्ञानयोगाय जानतम् समेषु समरूपाय लम्बोदरनमोऽस्तुते स्वाधीनानां गणाध्यक्ष सहजाय नमो नमः तेषामभेदभावेषु स्वानन्दाय च ते नमः निर्मायिकस्वरूपाणामयोगाय नमो नमः योगानां योगरूपाय गणेशाय नमो नमः शान्तियोगप्रदात्रेते शान्तियोगमयाय च किं स्तौमि तत्र देवेश अतस्त्वां प्रणमाम्यहम् ततस्तं गणनाथो वै जगादा भक्तमुत्तमम् हर्षेण महता युक्तो हर्षयन्मुनिसत्तमा श्रीगणेश उवाच त्वया कृतं मदीयं स्तोत्रं योगप्रदं भवेत् धर्मार्तकाममोक्षाणाम् यकं प्रभविष्यति इति योगप्रद योगप्रदगणेशस्तोत्रं समाप्तम्